कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता। माणिक्यमकुटाकार जानुद्वय विराजिता। इन्द्रकोपपरिक्षिप्त स्मरधूणाभजङ्गिका। कूडगुल्पा कूर्मभृष्टजयिष्णुप्रभदान्विता। नकतीतिथि सञ्जन्न नमज्जनतमो गुणा। पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणिमञ्जीरमण्डित श्रीपदाम्बुजा। मराळी मन्दगमना महालावण्यसेवतिः। सर्वारुणानवत्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्य शृङ्गस्था श्रीमन्नगरनायिका। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी।